व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फुटिगृचिरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतवृषदैरंशविप्लावयन्माम् आविर्भूयाद्दनकमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति पटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। पूर्वं यद्व्याख्यानं जातं तत्र एकः आक्षेपः उपस्थापितः आसीत्। एतस्मिन् प्रसंगे द्रव्यवच्चोपचाराः प्राप्नुवन्ति तद् यथा द्रव्येषु न एकेन घटेन अनेको युगपत् कार्यं करोति एवं इमम् आकारं न अनेको युगपत् उच्चारयेत्। एतस्य आक्षेपस्य निराकरणं कथं भवितुमर्हति इति विषये भगवान् भाष्यकारः सम्यक्तया प्रतिपादयति। यद्यप्युच्यते द्रव्यवच्चोपचाराः प्राप्नुवन्ति, अर्थात् यदा तत्र घटद्रव्यं भवति एकस्मिन् काले एकेन घटेन एकः एव जनः कार्यं कर्तुमर्हति। तत्र अनेके जनाः एकं घटम् उद्दिश्य युगपत् कार्यं कर्तुं नार्हन्ति। तथैव एकः चेत् अकारः तर्हि तम् एकम् अकारं युगपदेव अनेके जनाः नोच्चारयितुमर्हन्ति इति तावत् अयम् आक्षेपः दत्तः आसीत्। भाष्यकारः प्रतिपादयति भवेत् यद् असम्भवि कार्यं तन्न अनेको युगपत् कुर्यात् यत्तु खलु सम्भवि कार्यम् अनेकोपयुगपत् करोति तद् यथा घटस्य स्पर्शनं दर्शनं च। तात्पर्यं किमस्ति एतस्य वाक्यस्य? यद् एवं भूतं कार्यं युगपत् अनेके नैव कर्तुमर्हन्ति न च शक्नुवन्ति तत्कार्यं तु युगपत् एकस्मिन्नेव काले न भवितुमर्हति अनेकैः जनैः। किन्तु यत् एवं भूतं कार्यं यत् सम्भवम् अनेके जनाः युगपदेव तत्कार्यं कर्तुमर्हन्ति तत्कार्यं कर्तुं शक्यते। यथा घटेन जलस्य आहरणं, घटेन अन्यस्य कस्यचित् वस्तुनः आहरणं एककालावच्छेदेन युगपत् नहि अनेके कर्तुमर्हन्ति, यतोहि तत्कार्यम् असम्भवी भवति। किन्तु घटस्य दर्शनं शतशः अपि जनाः कर्तुमर्हन्ति एककालावच्छेदेन युगपदेव। एवं घटस्य स्पर्शनमपि तत्र 4-5-10 वा कर्तुमर्हन्ति। अतः तत्कार्यं भवितुमर्हति। एवमेव यत् कार्यं सम्भवेत् तत् यथा सर्वे तत्र एककालावच्छेदेन कर्तुमर्हन्ति तथैव अकारस्य उच्चारणमपि अनेके कर्तुमर्हति, यतोहि अकारस्य उच्चारणं सम्भवी भवति एककालावच्छेदेन युगपदेव। अतः अनेकेपि युगपत् कर्तुमर्हन्ति
तत्र न कश्चन दोषः इति भाष्यकारः प्रतिपादयति। संभवि चेदं कार्यम अकारस्य उच्चारणं नाम अनेकोपि तत् युगपत् करिष्यति। तो आकारस्य उच्चारणं तर्हि संभवं वर्तते। अनेके जनाः युगपदेव तत्र तस्य उच्चारणं कर्तुम् अर्हन्ति। एवं रूपेण तस्य आक्षेपस्य समाधानं भवति। एतस्मिन् उपरि अपि एकः आक्षेपः भवति, आन्यभाव्यं तु कालशब्दव्यवायात् इति आक्षेपः भवति वार्तिककारस्य। आन्यभाव्यं तु कालशब्दव्यवायात्, आन्यभाव्यं तु अकारस्य। आन्यभाव्यम् इति शब्दस्य किं तात्पर्यम्? अत्र एतस्य व्युत्पत्तिः द्विधा भवितुमर्हति। अन्यस्य भावः अन्यभावः, अन्यभावः एव आन्यभाव्यं स्वार्थेष्य प्रत्यये सति अन्यभाव्य शब्दस्य निष्पत्तिर्भवति। अथवा अन्यस्य भावः अन्यः भावः अन्यभावः, अत्र कर्मधारय समासः। अन्यभावस्य भावः आन्यभाव्यम् एवं भावे विषय कृत्वा एतस्य व्युत्पत्ति भवितुमर्हति। कुतः काल अकारस्य आन्यभाव्यम् अर्थात् तस्य भिन्नता कथं भवितुमर्हति? आन्यभाव्य नाम तस्य भिन्नत्वं। यतोहि यदा युगपत् तस्य उच्चारणं करिष्यन्ति अकारस्य, तर्हि उच्चारणकर्तृभेदात् अकारभेदः भविष्यति इति तात्पर्यम्। कुतः? कालशब्दव्यवायात्। कालस्य शब्दस्य इति कालशब्दौ, कालशब्दयो व्यवायः इति कालशब्दव्यवायात्, तस्मात् कालशब्दव्यवायात् अर्थात् कालव्यवायात् शब्दव्यवायात् च द्वन्द्वान्ते च श्रूयमाणं पदं प्रत्येकमपि सम्बध्यते इति कृत्वा व्यवायशब्दस्य तत्र शब्दशब्दादपि तत्र सम्बन्धः, कालशब्दादपि सम्बन्धः, तेन कालव्यवायात् शब्दव्यवायात्। व्यवाय इति शब्दः व्यवधानवाचकः, कालव्यवधानात् शब्दव्यवधानात् इति। तत्र कालव्यवायः कुत्र भवति, शब्दव्यवायः कुत्र भवति? एतस्य किञ्च उदाहरणम् अत्रोच्यते। कालशब्दव्यवायात् दण्ड अग्रम्, अत्र कालव्यवायः। कथं कालव्यवायः? दण्डघटकायाः तत्र डकारघटकायाः अकारः, तस्य अनन्तरम् अग्रम् इत्यत्र अग्रघटकः अकारः, अत्र कालव्यवायः। यतोहि अत्र यदा संहितायाः अविवक्षा क्रियते तदा अर्धमात्राधिककालस्य व्यवायः भवति। यथा दण्ड अग्रम इत्युच्यते, दण्डाग्रम उच्चार्यते चेत् तर्हि अत्र सन्धि भविष्यति, तेन दण्डाग्रम इति स्यात्, सन्धौ सत्यम्। अत्र तु किं भवति? दण्ड अग्रम, अत्र एकस्याः मात्रायाः व्यवायः इति कालव्यवायः। अतएव अत्र कालव्यवायस्य उदाहरणमिदं दत्तं वर्तते। दण्ड अग्रम, एवं रूपेण शब्दव्यवायात् दण्डः, अत्र दकारघटकः अकारः, डकारघटकः अकारः, तो उभयोः अकारयोः मध्ये तत्र णकारस्य डकारस्य व्यवधानं वर्तते। शब्दद्वय व्यवधानं, शब्दद्वय नाम वर्णद्वय व्यवधानं, दण्डः इत्यत्र। तेन अत्र शब्दव्यवायः भवति। अत्र शब्दव्यवायात् कालव्यवायात् अकारस्य भिन्नता भवति, एकत्वं न भवति। न च एकस्य आत्मनः व्यवायेन भवितव्यम्,
भवति चेत् भवति अन्यभ्याप्यम अकारस्य। यतो हि एकस्यैव जनस्य मध्ये व्यवधानं न भवितुमर्हति। भवति चेत् एकः एव जनः न भवति, तत्र अनेके भवन्तु इति तत्र प्रतीयते। लोकेऽपि तथा एकस्यैव जनस्य तत्र व्यवहितिः न भवितुमर्हति। यदा जनद्वयं भवति, जनत्रयं वा भवति, तर्हि तेषां मध्ये तत्र कश्चन व्यवधानः भवितुमर्हति। एवमेव अत्रापि चेत् एकः एव अकारः, तर्हि कालव्यवायस्य शब्दव्यवायस्य स्थितिः न भवितुमर्हति। भवति चेत् अन्यभाव्यम् अकारस्य, अर्थात् अकारस्य भिन्नता वर्तते। दकारघटकः अकारः भिन्नः, डकारघटकः अकारः भिन्नः। अनयोः मध्ये तत्र नकारस्य डकारस्य व्यवधानं वर्तते। एवं रूपेण तत्र कालव्यवायविषयेऽपि दण्ड अत्र ड घटकः अकारः भिन्नः, अग्रम् इत्यत्र अकारः भिन्नः। उभयोर्मध्ये तत्र एकमात्राकालिकः व्यवधानः वर्तते। एवं रूपेण तत्र व्यवधानं भवति। तेन ज्ञायते तत्र एकः एव अकारः न भवति, भिन्नः भिन्नः अकाराः सन्ति। अस्मात् हेतोः तत्र अकाराणाम् अनेकत्वात् तत्र व्यवधानं भवितुमर्हति। अन्यत्र तेषाम् उपलब्धिः भवितुमर्हति इति वक्तुं शक्यते। अत्र उच्यते चेत् युगपच्च पृथक् देशपृथक्त्वेषु अदर्शनात्, देशपृथक्त्वदर्शनात्। युगपच्च देशपृथक्त्वदर्शनात्, अर्थात् एकः एव अकारः नास्ति, भिन्नाः अकाराः सन्ति। युगपच्च देशपृथक्त्वदर्शनात् मन्यामहे अन्यभाव्यम् अकारस्य। कथं ज्ञायते? एक काल तत्र युगपत् अर्थात् एक कालावच्छेदेनैव देशपृथक्त्वदर्शनात्, देशेषु पृथक्त्वदर्शनात्, अर्थात् तत्र अमुकदेशे सः अकारः उच्चरितः, अमुकदेशे सः अकारः उच्चरितः, अमुकदेशे सः अकारः उच्चरितः इति कृत्वा देशानां पृथक्त्वात् देशानां पृथक्त्वात् पृथक् देशे तेषां दर्शनात् तत्र अन्यभाव्यम् अकारस्य अन्यभाव्यं वर्तते, अर्थात् तेषां भिन्नता वर्तते इति वक्तुं शक्यते। यदयं युगपच्च देशपृथक्त्वेषु उपलभ्यते अश्वः अर्कः अर्थः इति न हि एको देवदत्तः युगपत् सुरुघ्ने च भवति मधुरायाञ्च। यतो हि अयमकारः भिन्ने भिन्ने देशे पृथक् पृथक्तया उपलभ्यते। अनेन ज्ञायते एकः एव अकारः नास्ति, अपि तु भिन्नाः भिन्नाः आकाराः सन्ति। यथा एकः देवदत्तः शुघ्नदेशे दृष्टः, तस्मिन्नेव समये मथुरायां न द्रष्टुमर्हते। एवं रूपेणैव तत्र एकः एव अकारः, यः अश्वः इत्यत्र उपलब्धः सः अर्कः इत्यत्र उपलब्धः न भवेत्, किन्तु उपलभ्यते। अनेन ज्ञायते यत् अकारस्य भिन्नता वर्तते। अतः एकः एव अकारः नास्ति, अनेके अकाराः सन्ति। वस्तुतः अयं यः विचारः वर्तते, सः विचारः जातिस्फोटमादाय व्यक्तिस्फोटमादाय वर्तते। जातिस्फोटमादाय तत्र तस्य एकत्वं साध्यते, व्यक्तिस्फोटमादाय तस्य भिन्नत्वं साध्यते। तो तत्र व्यक्तिस्फोट, यद्यपि जातिपक्षस्वीकारेपि व्यक्तीनां तत्र नान्तरीयतया बोधः भवति, किन्तु जातिपक्षस्वीकारेपि अवच्छेदकतया तद् व्यक्तिपक्षस्वीकारेपि अवच्छेदकतया जातेः प्रतीतिर्नान्तरीयता भवितुमर्हति।
व्यक्तिपक्षस्वीकारे नान्तरीयकतया तत्र जातिपक्षस्वीकारे नान्तरीयकतया व्यक्तिपक्षस्य ज्ञानं भवितुमर्हति। यतो हि तत्र जातिपक्षस्वीकारेपि तत्र जाति क्वचिदाश्रिता इति कृत्वा व्यक्तीनामपि तत्र ज्ञानं गृह्यते। व्यक्त्यैव तत्र व्यवहारोपपत्तिः भवति। यत्र कुत्रापि तत्र जातिपक्षमादाय व्याहारोपपत्तिः तत्र जातिपक्षमादाय, यत्र च व्यक्तिपक्षमादाय व्याहारोपपत्तिः तत्र व्यक्तिपक्षमादाय व्यवहारः प्रवर्तते। किन्तु शास्त्रे तथा विचारः भवति, कः पक्षः ज्ञायान् इति कृत्वा। अत्र व्यक्तिपक्षमादाय एते विचाराः अत्र प्रभवन्ति। अतएव अत्र न हि एको देवदत्तः युगपत् सृगणे च भवति मधुरायां च इति कथनेन भगवान् भाष्यकारः व्यक्तिपक्षं स यदेति व्यक्तयः भिन्नाः भवन्ति इति कृत्वा यः देवदत्तव्यक्तिः शुघ्ने दृष्टः वर्तते स एव तस्मिन्नेव काले तत्र मधुरायां नैव द्रष्टुमर्हते। एवं रूपेण तत्र एतादृशः विचारः दत्तः। एवमेव तत्र अकाराः अपि भिन्नाः सन्ति। अश्वः इत्यत्र भिन्नः, अर्कः इत्यत्र भिन्नः, अर्थः इत्यत्र भिन्नः। एवं एतेषां व्यक्तिपक्षे अनेकत्वं साध्यते इति तत्र युगपच्च देशपृथक्त्वदर्शनात् अनेन हेतुना। अपरः अपि हेतुः एकः प्रदर्श्यते। यदि पुनरिमे वर्णाः शकुनिवत् स्युः, अयं पक्षः जातिपक्षमादाय वर्तते। तद् यथा शकुनयः आशुगामित्वात् पुरस्तात् उत्पतितः पश्चात् दृश्यन्ते, एवं अकारः द इत्यत्र दृष्टः ण्ड इत्यत्र दृश्यते। अर्थात् जातिपक्षः एव भवतु, किन्तु शकुनिवत् एतेषां प्रयोगः वर्तते। यथा शकुनयः आशुगामिनः भवन्ति, शीघ्रं गच्छन्ति। कदाचित् ये तत्र पूर्वं दृष्टाः वर्तन्ते, पुरस्तात् दृष्टाः वर्तन्ते, तत् उत्प्लुत्य च ते पश्चात् अपि दृश्यन्ते। एवमेव अयम् अकारः यथा दकारे दृष्टः अनन्तरं डकारेपि दृश्यते। तो शकुनविद एतेषां स्थितिः भवतु इति जातिवादिनः विचारः वर्तते। व्यक्तिवादिनः तत्र कथयन्ति नैवं शक्यम्, अनित्यत्वम् एवं स्यात्। अर्थात चेत शकुनिवत् एतेषां तत्र एकत्वमादाय विचारः भवति चेत् तर्हि वर्णानाम् एतेषाम् अनित्यत्वं स्यात्। नित्याश्च शब्दाः नित्याः सन्ति। नित्येषु च शब्देषु कूटस्थैः अविचालिभिर्वर्णैः भवितव्यम् अनपायोपजन विकारिभिः। नित्य शब्दस्य लक्षणमिदं बहुत्र भगवता भाष्यकारेण दर्शितम्। तदेव लक्षणमत्रापि प्रदर्श्यते। नित्येषु शब्देषु कूटस्थैः अविचालिभिः वर्णैः भवितव्यम् अनपायोपजन विकारिभिः। अर्थात ये नित्याः पदार्थाः भवन्ति तत्र ते कूटस्थाः भवन्ति। एकस्मात् देशात् अन्यत्र देशं न गन्तुमर्हन्ति, नित्याः एवम् अविचालिनः भवन्ति, तेषां कुत्रापि चलनं भवितुमर्हति। एवंभूताः वर्णाः नित्याः सन्ति, ये यत्र सन्ति तत्रैव भविष्यन्ति, अन्यत्र न भवितुमर्हन्ति। तेऽपि कूटस्थाः भवन्ति, अविचालिनः भवन्ति। अनया अनपायोपजन विकारिभिः तेषां तत्र कश्चन अपायः नाम तत्र कश्चन तत्र कस्यचित् अवयवस्य तत्र हानिर्न भवति, तत्र तेषाम् अभावः न भवति, उपजनं नाम वृद्धिः, तत्र कश्चन वृद्धिर्नापि जायते, विकारोऽपि न भवति। अत्र अपाय इत्यनेन लोपस्य, उपजन इत्यनेन आगमस्य, विकार इत्यनेन आदेशस्य एतेषां सत्रयाणाम् अपि निरासः भवति
अनेन कथनेन तस्मात् हेतोः यः नित्यः भवति सः कुत्रापि न गन्तुमर्हति, एकत्रैव तिष्ठति। एवमेव वर्णाः ये नित्याः सन्ति, वर्णाः चेत् नित्याः वर्तन्ते तर्हि तत्र कुत्रापि तेषां तत्र विकारादिकं न भवितुमर्हति। अतः द इत्यत्र दृष्टः अकारः डकारः इत्यत्र पुनः कथं दृश्येत? अतः नित्याः शब्दाः सन्ति। यदि चायं द इत्यत्र दृष्टः ड इत्यत्र दृश्येत नायं कूटस्थस्य कूटस्थ न भवितुमर्हति। एवं रूपेण तत्र तेषां नित्यता बाधिता भवति। यतो हि दण्ड इत्यत्र दडि धातोः घञ् प्रत्यये कृते सति दण्डशब्दः निष्पद्यते। तेन इनित्यादिर्नित्यम् इति सूत्रेण दण्डशब्दः अद्युदात्तः भवति। दकारघटकः अकारः उदात्तः, डकारघटकः अकारः अनुदात्तः। एवं रूपेण तस्य दण्ड इत्यत्र उदात्तानुदात्तस्वरभेदेन भिन्नता भवति। न हि एकस्यैव उदात्तत्वपरित्यागेन अनुदात्तत्वं भवितुमर्हति। अर्थात् उदात्तगुणविशिष्टः अकारः भिन्नः, अनुदात्तगुणविशिष्टः अकारः भिन्नः। एवं रूपेण भिन्नत्वं वर्तते। तो रूपान्तरपरिग्रहात् एतेषाम् अनित्यत्वप्रसङ्गः भवति। तस्मात् भिन्ना एव अनित्याः एव आकाराः इति तत्र भवति। यदा अनित्याः तर्हि एतेषां तत्र स्वरूपस्य एकत्वेन ग्रहणं कथं भवति? तो प्रत्यभिज्ञा तादृशी बुद्धिर्भवति। कथं तादृशी बुद्धिः भवति? तत्र कारणं किं वर्तते? तो आकृतिनिबन्धना सा प्रत्यभिज्ञा। यतो हि यः अकाराकृतिः दकारे दृष्टा स एव अकाराकृतिः डकारेऽपि वर्तते इति कृत्वा तेषां तादृशस्य स्वरूपस्य दृष्टिर्भवति इति तत्र स्वरूपं तादृशं वर्तते। यदुच्यते यदि पुनरिमे वर्णाः आदित्यवत् स्युः, अर्थात् पुनः एकः तत्र एकत्वसाधकस्य। यदि अकाराः सर्वे वर्णाः एक तत्र वर्णः अकारः वर्णः एकः एव अस्ति, अनेकाः अनेके न सन्ति अकाराः, तेषां सर्वत्र यद् उपलब्धिः वर्तते आदित्यवद् वर्तते। तद् यथा एकः आदित्यः अनेकाधिकरणतः युगपत् पृथक् देशेषु देशपृथक्त्वेषु उपलभ्यते। यतः एकः एव आदित्यः सूर्यः, अनेकाधिकरणस्थाः जनाः तं द्रष्टुमर्हन्ति। यः शुभ्रे आदित्यं पश्यति स एव मधुरायामपि तत्र द्रष्टुमर्हति। वाराणस्यां यः पश्यति सः प्रयागेऽपि द्रष्टुमर्हति। यथा आदित्यः एकः एव पृथक् देशपृथक्त्वेषु उपलभ्यते, एवं अकारोऽपि देशपृथक्त्वेषु लभ्यते, किन्तु सः अकारः आदित्यवत् एकः एव वर्तते इति कस्यचित् नित्य तत्र एकत्ववादिनः समाधानं वर्तते। तत्रोच्यते आदित्यवद् यद् उदाहरणं दत्तं वर्तते भवता तन्न समीचीनं। विषमः उपन्यासः। कथं विषमः उपन्यासः? नैको दृष्टा आदित्यम अनेकाधिकरणस्थं युगपत् देश पृथक्तेषु उपलभते। अर्थात यद्यपि आदित्यः देश पृथक्तेषु तत्र उपलभ्यते, जनाः पश्यन्ति, किन्तु द्रष्टा यः भवति सः द्रष्टः एकः एव द्रष्टः आदित्यम् अनेकाधिकरणस्थः सन् तम् आदित्यं न द्रष्टुमर्हति। एकः जनः एकत्रैव तम् आदित्यं पश्यति। एवमेव यचेत् एकः अकारः तर्हि तस्य देशपृथक्तेषु कथं ग्रहणं भवितुमर्हेत्? यतो हि भिन्नः अकाराः सन्ति। इति कृत्वा अकारस्य ग्रहणं भिन्न
भिन्नैः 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 कर्तृभिः तत्र तेषाम् उच्चारणादिकं कर्तुं शक्यते। अतः आदित्यवत् यत् उदाहरणं वर्तते तत् समीचीनं नास्ति इति तत्र समाहितिः भवति। तदा तत्र कथ्यते एवमपि नास्ति, अकारमपि नोपलभते। कथम अकारं नोपलभते, किं कारणम्? अत्र शब्दस्य किं लक्षणं वास्तविकं वर्तते तच्च येनोच्चारितेन शासना लांगूर ककुद विषाणः संप्रत्ययः स शब्दः एवं रूपेण तत्र प्रतिपादिता यद्यपि वर्तते, किन्तु अत्र शब्दशब्दस्य सम्यक्तया लक्षणं भगवता भाष्यकारेण प्रतिपादितं। श्रोत्रोपलब्धिर्बुद्धिनिर्ग्राह्यः प्रयोगेण विज्वलितः आकाशदेशः शब्दः इति लक्षणं शब्दस्य वर्तते। किं तात्पर्यम् एतस्य? श्रोत्रोपलब्धिः, तो श्रोत्रोपलब्ध्या आकाशदेशत्वं शब्दस्य भवति। यतो हि तत्र तर्कसङ्ग्रहे प्रतिपादितं शब्दगुणकम् आकाश एवं रूपेण। तो श्रोत्रोपलब्धि, तो श्रोत्रेण उपलब्धिः भवति शब्दस्य। बुद्धिनिर्ग्राह्यः अर्थात बुद्ध्या तस्य ग्रहणं भवति। प्रयोगेण अभिज्वलितः, प्रयोगेण तस्य संप्राप्तिः भवति। एतस्य सर्वस्य किं तात्पर्यम्? श्रोत्रोपलब्धि इत्यस्य तात्पर्यं वर्तते वैखरी ध्वनिना शब्दः गृह्यते, तत्र शब्दः साक्षात् क्रियते। बुद्धिनिर्ग्राह्यः किं नाम? तत्र वैखरी ध्वनिना तत्र मध्यमानाद उत्साहिता भवति। मध्यमानादेन स्फोटरूपः शब्दः तत्र गृह्यते बुद्ध्या। अतः बौद्ध जगति एव शब्दः प्रकाश्यते, स्फोटात्मकः शब्दः प्रकाश्यते। प्रयोगेण अभिज्वलितः, एतस्य किं तात्पर्यम्? अर्थात बुद्धिनिर्ग्राह्यः स एव शब्दः मध्यमानादेन तत्र प्रयोगेण प्रयुज्यते इति प्रयोगः ध्वनि। प्रयोग शब्दः अत्र प्रयोगेण अर्थात तस्य व्यवहारेण इति अर्थः नास्ति। प्रयुज्यते इति प्रयोगः प्रपूर्वक युजिर्योगे इति धातोः अत्र घञ प्रत्ययः भावे वर्तते। प्रयोगः ध्वनिः, प्रयुज्यते इति प्रयोगः ध्वनिः। तो प्रयोगेण अभिज्वलितः नाम अभिव्यक्तः, अर्थात अभिव्यज्यते शब्दः। पूर्वं किं भवति? वैखरी ध्वनिना उच्चार्यते इत्यस्य तात्पर्यं भवति श्रोत्रोपलब्धिः। यतोहि वैखरी ध्वनिः एव श्रोत्रग्राह्यः भवति। अनन्तरं बुद्धिनिर्ग्राह्यः, अत्र मध्यमानादेन तस्य स्वरूपं प्रकटितं भवति। अनन्तरं मध्यमानादेन सः शब्दः अभिव्यक्तः भवति। अतः प्रयोगेण ज्वलितः, प्रयोगेण ध्वनिना अर्थात मध्यमा ध्वनिना सः अभिज्वलितः भवति, स्फोटरूपेण प्रकाशितः भवति। तादृशः शब्दः वर्तते। आकाशदेशः शब्दः इति कृत्वा ध्वनिरूपः यः शब्दः सः आकाशदेशः, स्फोटात्मकः यः शब्दः सः तत्र बुद्धिस्थः भवति। बुद्धिस्वरूपेण तत्र स्वरूपं प्राप्यते। अतः अत्र आकाशदेशत्वं नाम तत्र बुद्धिने तत्र
ध्वनिरूपस्य तस्य तत्र आकाशदेशत्वं वर्तते। एकं च पुनराकाशम्, आकाशं तत्र एकं वर्तते। अस्माद्धेतोः अकारस्यापि तत्र एक कालावच्छेदेन उपलब्धिः तत्र न भवितुमर्हति इति कस्यचित् तत्र समाधानं वर्तते एकत्ववादिनः। तदा तत्र एकत्ववादिनः नाम जातिवादिनः। व्यक्तिवादी पुनः अपि कथयति आकाशदेशा अपि बहवः वर्तन्ते। यावता बहवः तस्मात् अन्य भाव्यम अकारस्य आकाशदेशाः बहवः कथं भवन्ति कुर्वन्ति इत्थमेव विचारणीयम्। वस्तुतः एकम् आकाशं शब्दगुणकम् आकाशं विभु नित्यं च इति तत्र तर्कसंग्रहे प्रतिपादितं वर्तते। तेन आकाशदेशः भव इत्यस्य किं तात्पर्यम्? तत्र महाकाशं यद्यपि एकं वर्तते किन्तु उपाधिभेदात् आकाशस्य भिन्नता। यद्यपि नैयायिकाः आकाशत्व जातिं न स्वीकुर्वन्ति, आकाशत्वं धर्मं स्वीकुर्वन्ति। व्यक्तेरभेदः इत्यस्य जाति बाधकः वर्तते इति तेषां मते वर्तते। किन्तु वैयाकरणाः आकाशत्वं जातिमपि स्वीकुर्वन्ति। उपाधिभेदात् आकाशस्य भिन्नत्वात्, यथा मठाकाशः घटाकाशः एवं रूपेण आकाश शब्दः तत्र पुल्लिङ्गोऽपि वर्तते नपुंसकलिङ्गोऽपि वर्तते। उभयत्र तादृशः प्रयोगः दृश्यते। आकाशः इत्यपि वर्तते, आकाशम् इत्यपि वर्तते। तो आकाशदेशोऽपि बहवः। कथम् आकाशदेशः यथा कथम् अस्माभिः उक्तं वर्तते तत्र उपाधिभेदात्। यदा तत्र वाराणस्यवच्छिन्नः आकाशः भिन्नः, प्रयागवच्छिन्नः आकाशः भिन्नः, उपाधिभेदात् देशभेदात् आकाशभिन्नत्वं तत्र स्थाप्यते आरोपेण। एवं रूपेण तत्र आकाशदेशः बहवः इति भाष्यकारस्य तात्पर्यं वर्तते। यावतः बहवः तस्मात् अन्यभाव्यम् अकारस्य यदा उपाधिभेदात् यतो हि आकाशभेदः भवति इति कृत्वा तत्र एवं रूपेण तत्र भिन्नाः उच्चारणकर्तारः सन्ति। फलतः तत्र अकारस्य भेदः तथैव जायते यथा आकाशस्य। एवं उपाधिभेदात् अकारस्य भिन्नता इति तात्पर्यं वर्तते। अनन्तरं तत्र उच्यते सिद्धान्तपक्षम्। सिद्धान्तपक्षः कः? अत्र जातिपक्षमादाय अनेकाः आक्षेपाः प्रदत्ताः। व्यक्तिपक्षमादाय अनेकाः तत्र अनेके पक्षाः उपस्थापिताः। एतेषां विचाराणां कुत्रापि तत्र समाहितिः कुत्रापि भवेत् इति सर्वं विचारि, अर्थात् व्यक्तिपक्षेपि हेतून् प्रदर्श्य समाधानं प्रदर्श्य, जातिपक्षेपि हेतून् प्रदर्श्य समाधानं प्रदर्श्य, अनन्तरं भगवान् भाष्यकारः समाधानं वदति। आकृतिग्रहणा सिद्धम्, अर्थात् आकृतिग्रहणा आकृतिर्नाम किम्? तत्र आक्रियते स्वरूपं प्रतिपाद्यते अनया सा आकृतिः। स्वरूपेण प्रतिपादनं यया भवति सा आकृतिः भवति किल। अवर्णाकृतिः उपदिष्टा सर्वम् अवर्णकुलं ग्रहीष्यति इति। तो अवर्णाकृतिः एकः एव अवर्णाकृतिः भवति, सा उपदिष्टा सर्वम् अवर्णकुलं ग्रहीष्यति। ये ये अवर्णाः सन्ति तेषां सर्वेषां ग्रहणं भवति।
यदा तत्र एकं द्वौ त्रीन् वा मनुष्यान् दृष्ट्वा तत्र जातिः स्थाप्यते, एवं भूता मनुष्यत्व जाति भवति। तर्हि एकम् एवं जनं दृष्ट्वा अयं मनुष्यः इति ज्ञानं भवति। एवं रूपेण यदा अवर्णाकृतिः उदिष्टा भवति, एकमेव अवर्णं दृष्ट्वा अन्यमपि अन्यान् अवर्णान् वयं जानीमः, अयम् अवर्णः, अयम् अवर्णः, अयम् अवर्णः इति। एवं रूपेण अवर्णाकृतिः उदिष्टा सर्वम् अवर्णकुलं ग्रहीष्यति, सर्वेषाम् अवर्णानां ग्रहणं भविष्यति। तथैव विवर्णाकृतिः उवर्णाकृतिः, तथैव इवर्णाकृतिः उवर्णाकृतिः कथनस्य किं तात्पर्यं? वस्तुतः अत्र चेत् अवर्णाकृतिः कथ्यते, कदाचित् भ्रमः भवेत्, अवर्णे तत्र आकृतिपक्षः गृह्यते अन्यत्र न। अतः भगवान् भाष्यकारः कथयति एवं नास्ति, सर्वेषु वर्णेषु तत्र आकृतिपक्षः वर्तते। यथा तत्र अवर्णपक्षे तथैव इवर्णपक्षे तथैव उवर्णपक्षे रिवर्ण द्रिवर्ण ए वर्ण एवं रूपेण सर्वेषु वर्णेषु तत्र सः पक्षः आश्रियते। अतएव तत्र पुनः प्रश्नः भवति, यदा तत्र जातिः पक्षः आकृतिः जातिः इति भवति, आकृतिः तत्र जातिः कथम् आकृतिग्रहणा जातिः इति रीत्या तादर्थात् ताच्छाब्दम्। यतोहि आकृतिः जात्यै वर्तते इति कृत्वा आकृतौ अपि जातिव्यवहारः वर्तते। अत्र जातिविषये तत्र स्त्रीप्रत्यये सम्यक्तया प्रतिपादितं वर्तते। जातेरस्तिरविषयात् इति सूत्रे तस्मिन् विवेचने एतस्य महद्विवेचनं भविष्यति। तत्र कथं तत्र जातिपक्षः श्रीयते, किं वा तस्य स्वरूपं वर्तते, अधुना तु तत्र सामान्यरीत्या प्रतिपाद्यते। तत्र सामान्यरूपेण आकारजातिः सर्वप्रदेशेषु निर्दिश्यते। तत्र पूर्वम् अस्माभिः उक्तमासीत्, पक्षद्वये स्वीकारेपि न काचन हानिः। जातिपक्षः श्रीयते चेत् नान्तरीयतया व्यक्तिपक्षस्य ग्रहणं भवति, यतोहि जात्याश्रयतया व्यक्तीनां ग्रहणं वर्तते। एवं व्यक्तिपक्षम् आश्रियते चेत् अवच्छेदकतया जातेर्ग्रहणं भविष्यति। यतोहि कस्यचित् तत्र भानं यद्भवति वस्तुनः, तत्र यत्किञ्चित् विशिष्टतया एव भानं भवति, अन्यथा निर्विकल्पक प्रतिपत्तिः स्यात्। सविकल्पक प्रतिपत्तौ तद्विशेषण विशिष्टस्य स्वरूपं भासते। तत्र अवच्छेदकतया येषां भानं भवति के सन्ति ते? जातिः, विशेषणं, धर्मः, उपाधिः, एते अवच्छेदकाः भवन्ति। एतेषाम् अवच्छेदकतया ज्ञानं भवति, विशेषणस्यापि ज्ञानं भवति अवच्छेदकतया, जातेरपि अवच्छेदकतया ज्ञानं भवति, एवं धर्मस्यापि अवच्छेदकतया ज्ञानं भवति, उपाधेरपि अवच्छेदकतया भानं भवति। फलतः अत्र एतेषामपि भानं भवति, किन्तु यत्र जातिपक्षमादाय व्यवहारस्य उपपत्तिः तत्र जातिपक्षः श्रीयते। यत्र च व्यक्तिपक्षमादाय व्यवहारस्य उपपत्तिः तत्र व्यक्तिपक्षः स्वीक्रियते। अतएव वैयाकरणमते जातिपक्षः व्यक्तिपक्षः पक्षद्वयम् आश्रियते। यथा नैयायिकाः जातिविशिष्ट व्यक्तिवादिनः सन्ति, मीमांसकाश्च जातिवादिनः सन्ति, वैयाकरणाश्च क्वचित् जातिपक्षम् आश्रयन्ति, क्वचित् व्यक्तिपक्षम् आश्रयन्ति, केवलम् एकमेव क्वचित् जातिविशिष्ट व्यक्तिपक्षमपि आश्रयन्ति। यतोहि एतेषां पक्षविषये चिन्तनं वर्तते, तत् लक्ष्यसिद्धये वर्तते।
यादृशं लक्ष्यं तादृशः पक्षः श्रूयते चेति जातिपक्षमादाय लक्ष्यसिद्धिः अस्माकं कृते आवश्यकी भवति चेत् तत्र जातिपक्षः श्रूयते व्यक्तिपक्षमादाय चेत् लक्ष्यसिद्धिः अस्माकं कृते आवश्यकी भवति चेत् तत्र व्यक्तिपक्षः श्रूयते जातिविशिष्ट व्यक्तिपक्षमाश्रित्य लक्ष्यसिद्धिः क्वचित् अस्माकं कृते आवश्यकी भवति चेत् तत्र सोऽपि पक्षः श्रूयते इति एवं रूपेण तत्र स्वरूपं वर्तते। तत्र प्रत्याहारेऽपि अकार जातेरेव निर्देशात् तस्यास्य विरुद्धत्व प्रतिज्ञानात् शास्त्रांशे तस्य एव प्रतिपत्ति विधानं वर्तते। एवं रूपेण तत्र जाति निर्देशेन तत्र केवलम अकार तत्र ह्रस्वस्य अकारस्य दीर्घस्य आकारस्य ग्रहणं भवति। यथा अष्टन् आविभक्तो इत्यत्र सत्यपि जाति निर्देशे दीर्घोच्चारण सामर्थ्यात् ह्रस्वस्य ग्रहणं न भवति। कथं तत्र दीर्घोच्चारण सामर्थ्यात् अनेन किं जातम् अष्टानाविभक्तो इत्यत्र व्यक्तिपक्षः एव भवति। जातिपक्षस्य यदि ज्ञानं क्रियते चेत् तर्हि तत्र ह्रस्वस्यापि तत्र आपत्ति भवितुमर्हति। किन्तु अत्र ये जातिवादिनः ते कथयन्ति अष्टानाविभक्तो इत्यत्रापि जातिपक्षस्वीकारे न काचित् हानिः अत्र दीर्घोच्चारण सामर्थ्यात् अत्र ह्रस्वस्य ग्रहणं न भविष्यति एवं रूपेण ते तथा प्रतिपादयन्ति। अन्यथा ह्रस्वमेव उच्चारयन्ति। एवं रूपेण प्लुतस्य ग्रहणं न भवति। प्लुतस्य विषये स्मृतः इति न्यायात् प्लुतस्य विषये स्मृतः इति न्यायात् प्लुतस्य ग्रहणं न तत्र भवति अष्टानाविभक्तो इत्यत्र। यतो हि यस्मिन् विषये प्लुतस्य विधानं भवति तत्रैव प्लुतः प्रवर्तते सर्वत्र न प्रवर्तते। प्लुतस्य अतएव प्लुत विधायकानि तत्र सूत्राणि तादृशानि सन्ति येषां चर्चा अग्रे भविष्यति। तो प्लुतस्य विषये स्मृतः अर्थात् विषये प्लुताः क्रियन्ते सर्वत्र न क्रियन्ते इति कृत्वा सर्वत्र दीर्घादिना व्यक्तिचत्र जातिपक्षेऽपि प्लुतादीनां ग्रहणं न प्रवर्तते इति तात्पर्यम्। तत्र सिद्धान्तपक्षेऽपि अपरोऽपि एकः तत्र हेतुः प्रदत्तः वर्तते। कः हेतुः? तो तदवच्च तपरकरणम् एवं च कृत्वा तपराः क्रियन्ते आकृतिग्रहणेन अतिप्रसक्तम्। अर्थात् तत्र तपराः भवन्ति। यदा अत इय अत्र अत इयत्र अत इति तपरकरणं वर्तते। एवं रूपेण तत्र वृद्धिरादैच इत्यत्र आत् इति तपरकरणं वर्तते। एवं ऐति इति तपरकरणं वर्तते। एवं सर्वत्र तथा बोध्यम्। आकृतिपक्षे यत् तथैव तत्र तादृशं स्वरूपं वर्तते इति कृत्वा तेन अत्र अतिप्रसक्ततायाः वारणाय यत् तपरकरणं वर्तते तेन ज्ञायते यत् आकृतिपक्षः एव भवति। तो या तत्र तपरकरणेन यस्मात् वर्णात् तपरः भवति तेन तद् आकृतिवन्तः एव वर्णाः गृह्यन्ते। यथा अत इत्यत्र अकारेण एकमात्रिकाः सर्वे वर्णाः गृह्यन्ते तत्र आकृतिपक्षे द्विमात्रिका तत्र न गृह्यते। एवं आतो इत्यत्र द्विमात्रिका एव वर्णाः सर्वेपि आकाराः गृह्यन्ते तत्र एकमात्रिकाः न गृह्यन्ते इति तस्य तात्पर्यम्। ननु च सवर्णग्रहणेन अतिप्रसक्तम् इति कृत्वा तपराः क्रियन्ते तस्य समाधानं भवति। यतो हि अकारस्य अनेके सवर्णाः वर्तन्ते इति कृत्वा तत्र तेषां सवर्णानां ग्रहणं न भवति। यादृशः वर्णः उच्चरितः तादृशः एव तत्र गृहीतः स्यात् इति कृत्वा तत्र तपरकरणं वर्तते इत्यपि समाधानं भवितुमर्हति तपरकरणस्य इति आक्षेपः कस्यचित् वर्तते। तत्र उच्यते भाष्यकारेण प्रत्याख्यायते तत् सवर्णे अणग्रहणम् अपरिभाष्यम आकृतिग्रहणात् अनन्याच्च। अर्थात तादृशं तपरकरणं प्रत्याख्यायते।
तत्र सवर्णानां ग्रहणं भवति इति यत् कथनं वर्तते तस्य प्रत्याख्यानम् अस्माभिः क्रियते। प्रत्याख्यानस्य तात्पर्यं किम्? यतोहि सवर्णानां ग्रहणं कथं भवति इति तावत् तत्र विचारणीयं वर्तते। सवर्णग्राहकं सूत्रं वर्तते अणुदिसवर्णश्च प्रत्ययः इति सूत्रम्। तस्य विषये अग्रे चर्चा भविष्यति, यतोहि तत्र वाक्यापरिसमाप्तिः न्यायः। तो वाक्यापरिसमाप्ति न्यायस्य वर्णानाम् उपदेशस्ताव उद्देशोत्तरकाल इति संज्ञा इति संज्ञोत्तरकाल सवर्णसंज्ञा इत्यादि रूपेण तत्र प्रतिपादितं, तस्य व्याख्यानम् अग्रे भविष्यति। अत एव अत्र तस्य व्याख्यानम् अस्माभिः न विचार्यते। तत्र तात्पर्यं किम्? अण्वित्यादि सूत्रविषये तत्र अणुदिसवर्णश्च तत्र अयुड् इत्यादि सूत्रविषये अणुदिसवर्णश्च प्रत्यय इति सूत्रस्य यावत् तत्र शाब्दबोधः न भवति तावत् पर्यन्तम् अकारः स्वकीयान् सवर्णान् ग्रहीतुं समर्थः नास्ति। अस्माद्धेतोः तत्र सवर्णानां ग्रहणस्य अप्राप्तेः सत्वात् तेषां ग्रहणं न भवितुमर्हति। अतः तदर्थं त्यक्तप्रकरणस्य तत्र यद् हेतुः दर्श्यते तन्न समीचीनमित्यर्थः प्रत्याख्यायते। अर्थात् अणुदिसवर्णस्य प्रत्यय इति प्राप्तं यत् सवर्णग्रहणं तत्र न भवितुमर्हति, अतएव तत् सवर्णग्रहणम् अस्माभिः प्रत्याख्यायते इति एतस्य तात्पर्यम्। सवर्णे अणग्रहणम् अपरिभाष्यम्। सवर्णविषये अणग्रहणम् अपरिभाष्यं वर्तते। आकृतिग्रहणात् अनेन किं भवति? अणुदिसवर्णस्य प्रत्यय इति सूत्रस्य प्रत्याख्यानमपि भगवान् भाष्यकारः अपि ददाति। प्रत्याख्यान विषयस्य किं स्वरूपं, प्रत्याख्यानस्य किं तात्पर्यं वर्तते इति विषये रैलरिक सूत्र भाष्य व्याख्यान समय तत्र अहं प्रतिपादयिष्यामि सम्यक्तया। प्रत्याख्यानस्य किं च तात्पर्यं वर्तते इति श्रवणं। तो अत्र सवर्णे अणग्रहणम् अपरिभाष्यम्। अपरिभाष्यं नाम किम्? तस्य सवर्णग्रहणस्य स्वरूपं प्रतिपादयितुं न शक्यते अनन्यत्वाच्च। तत्र अन्यत्वं नास्ति। अर्थात् आकृतिपक्षे एकः एव अवर्णः सर्वान् अवर्णान् ग्रहीष्यति चेत् तर्हि तस्य स्वरूपस्य अत्र आवश्यकता एव नास्ति। तदा उच्यते हलग्रहणेषु च, अर्थात् हलग्रहणविषये तत्र भवतु नाम तत्र तादृशस्वरूपस्य सम्प्राप्तिः स्यात्, किन्तु तत्र हलां किमपि सवर्णं नास्ति इति कृत्वा तत्र कीदृशस्य स्वरूपस्य प्राप्तिः स्यात् इति कृत्वा तदर्थम् आकृतिग्रहणम् आवश्यकम् इति चेत् किम् उच्यते? आकृतिग्रहणात् सिद्धम् इत्येव। अर्थात् आकृतिग्रहणात् इत्येषः सिद्धं भवति। तर्हि तत्र प्रश्नः भवति, कथं भिन्नत्वं जायते तेषां सर्वेषां? येन आकृतिग्रहणेन तेषां ग्रहणस्य आवश्यकता आपतति। अत्र विचार्यते। प्रत्युच्चारणे शब्दो विद्यते। एकः एव जनः चेत् एकम् एव वर्णं तत्र वारं वारम् उच्चरति। प्रत्येकं वर्णाः भिन्नाः भवन्ति। तो तेषां सर्वेषां वर्णानां ग्रहीतुं जातिपक्षः एव ज्ञायान् भवति। तदा वयं कथयामः तत्र 800 एतस्य उच्चारणं वयं कृतवन्तः। तर्हि एकः एव मन्त्रः, स एव मन्त्रः तत्र 800 संख्याकं कथं भवितुमर्हति? स तु एकः एव वर्तते। यतोहि 800 संख्याकम् उच्चारणं तस्य अस्माभिः विहितम् इति कृत्वा
प्रत्युच्चारणे शब्दो भिद्यते इति नियमस्य सत्वात् तेषाम् अष्टोत्तरशतत्वं सिद्ध्यति एकस्मिन्नेव मंत्रे। एवमेव तत्र वर्णविषयेपि यथा वर्णानां तत्र भिन्नभिन्नतया उच्चारणं भवति चेत् तर्हि तेषाम् अन्यत्वं जायते। यथा झलो झलि इति सूत्रं वर्तते, अवात्ताम् अवात्त इति उदाहरणम् अत्र दत्तं वर्तते। अत्र अवात्ताम् इति अत्र वस् धातुः भवति। वस् धातोः लुङ्लकारः अवस् लुङ् अनन्तरं तत्र द्विवचने तस् प्रत्ययः तत्स्थाने ताम् इति आदेशः भवति। अवसताम् इति भवति। चिलिलुङ् इति चिलिङ्, चिलि स्थाने चिले सिच् इति सिच् प्रत्ययः अवसताम् इति जायते। एकं सूत्रं वर्तते सहसि, सकारे परे सकार स्थाने तकारः भवति। अवस तो अवत सताम् इति जायते। बद् बृहलन्तस्याच इति सूत्रेण अत्र वत् इत्यत्र वकारस्य वृद्धिर्भवति, तेन अवात् सताम् इति भवति। अस्याम् अवस्थायां झलो झलि इति सूत्रेण झलः परस्य सकारस्य लोपः स्यात् झलि इति सूत्रार्थः। अत्र झलः भवति प्रथमतकारः, अवात इत्यत्र तकारः वातघटकः। अनन्तरं तत्र सकारः भवति सित्सकारः। अनन्तरं ताम् इति तत्र झल् भवति। अत्रापि यद्यपि एकः एव तकारः, यः वातघटकः वर्तते, यत्र यश्च ताम् घटकः वर्तते, किन्तु उच्चारणभेदात् तस्य भिन्नत्वं साध्यते। अदेव झलग्रहणेन तत्र उभयोः तकारयोः ग्रहणं भवति। तेन मध्ये पतितः यः सिचः सकारः तस्य अनेन सूत्रेण लोपः जायते, येन अवात्ताम् इति सिद्ध्यति। एवमेव अवात्त इत्यत्र अवात्त इति तत्र तस्मादेव वसधातोः लुङ्लकारे एव मध्यमपुरुषे बहुवचने तत्र थ इति आदेश तत्र भवति। तत्स्थाने त इति आदेशः भवति। अवस त इति तत्रैव चलचिलि सिच् अवस स त इति। अनन्तरं सः तेन सकारस्य तकारः बद्बृहन्तस्यनेन वृद्धिः अवात स त इति जायते। झलो झलि इति सूत्रेण अत्रापि सिचः सकारस्य लोपे सति अवात्त इति रूपम् एकः एव तकारः चेत् तत्र तादृशः पक्षः अवात् इत्यत्र यद्यपि तादृशः पक्षः आश्रीयते, तर्हि अत्र झलो झलि इति सूत्रस्य प्रवृत्तिः न स्यात्। किन्तु तत्र आकृतिपक्षम् आदाय तत्र एकः यद्यपि वर्तते, तत्र यः तकाराकृतिः अत्र अवात् इत्यत्र तकारे वर्तते, स एव तत्र तकाराकृतिः त घटकस्य तकारेपि वर्तते। एवं रूपेण आकृतिभेदात् भेदत्वं सिद्ध्यति। उभयोः तकारयोः झलग्रहणेन जलग्रहणस्य स्वरूपमागच्छति, तेन सिचः सकारस्य लोपः जायते। अनेन ज्ञायते यथा अच् विषये आकृतिपक्षः वर्तते, तथैव हल विषयेपि आकृतिपक्षः वर्तते। अतएव भाष्यकारेण कथितम् आकृतिग्रहणात् सिद्धम् इत्येव पक्षः हल विषये वर्तते। यत्र एतत् नास्ति अणसवर्णान् गृह्णाति। यत्र एतत् नास्ति अर्थात यत्र जातिपक्षः नास्ति तत्र अणसवर्णान् गृह्णाति। तात्पर्यम् अनेन किम् आयातम्? अनेन आयातं यत् शास्त्रविषये पक्षद्वयं वर्तते, व्यक्तिपक्षोऽपि वर्तते, जातिपक्षोऽपि वर्तते। व्यक्तिपक्षे अणदिसवर्णश्चाप् प्रत्ययः इति सूत्रस्य आवश्यकता भवति, जातिपक्षे नास्ति। किन्तु
व्यक्तिपक्षौ सत्यामपि व्यक्तिपक्षौ सत्यामपि जातिपक्षस्य आवश्यकता वर्तत एव। अन्यथा अत्र हल विषये तादृशस्य ग्रहणस्य आपत्तिः स्यात्। अतएव उक्तं यत्र एतत् नास्ति। यत्र एतत् नास्ति नाम यत्र जातिपक्षः नास्ति व्यक्तिपक्षः वर्तते तत्र एतस्य आवश्यकता वर्तते इति तात्पर्यम्। अन्यत् तत्र सिद्धांत समाधान वार्तिकं वर्तते रूप सामान्याद्वा। रूप सामान्याद्वा सिद्धमेतत्। रूप सामान्यं नाम किम्? तत्र तादृशस्य यत् स्वरूपं वर्तते तादृशं स्वरूपं अन्यत्रापि वर्तते। तद् यथा तानेव शक्तान् आच्छादयामः ये मथुरायां तानेव शालीन् भुञ्जमहे ये मगधेषु तदेव इदं भवतः कार्षापणं यद् मधुरायां गृहीतम् अन्यस्मिंश्चान्यस्मिंश्च रूप सामान्य तदेवम् इति भवति। एवं यहापि रूप सामान्यात् सिद्धम्। रूप सामान्यात् इत्यस्य तात्पर्यं किं भवति? रूप सामान्यात् इत्यस्य तात्पर्यं वर्तते यत् उभयोः स्वरूपं तत्र एकमेव प्रतीयते। यथा भवतां चित्राणि भवन्ति, तत्र भवतः एव तत्र 4-5 वा चित्राणि भवन्ति। तत्र भवतः एकमेव रूपं सर्वेषु चित्रेषु वर्तते। व्यक्तिशः चित्राणां भिन्नत्वादपि स्वरूपतः तत्र एकत्वं वर्तते। तथा